येनाक्षरसमान्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दावारिभिः तमस्यानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतो अस्मि मुनित्रयम्। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम धन्यवाद। वयम् आरम्भं कुर्मः। यथा अस्माकं गतवर्गे किञ्चित् एकसप्ताहः मध्ये गतः। अन्तिमवर्गः एवम् आसीत्। तत्र वयम् इदानीं सामान्यतः समासानां कश्चन परिचयः, के समासाः कथं भवन्ति इति परिचयः तु अस्माभिः कृतः। तदनन्तरम् अहम् एवं समासभेदसम्बन्धाः अन्ये केचन अंशाः इति विषयेपि मया प्रतिपादनम् आरब्धं। तत्र वयम् एकशेषः कः, तदनन्तरम् अलुक् समासः कः, तदनन्तरं नित्यसमासः कः, ततोपि उत्तरं असमर्थसमासः इति तावत्पर्यन्तम् अहं गतवर्गे विवरणं कृतवान्। एतावत्पर्यन्तम् अस्माकम् अन्तिमवर्गस्य विषयः आसीत्। यदा अस्माकं हस्ते यत् समासः इति पुस्तकमस्ति तस्य आधारेण एतावत्पर्यन्तं वयम् इदानीं दृष्टवन्तः। तदनन्तरम् अग्रिमः विषयः इदानीम् अस्माभिः द्रष्टव्यः। अग्रिमविषयः द्विधा भवति। तत्र केचन विषयाः इदानीं सन्ति। किञ्चित् कश्चन भागः आरम्भे अद्यतनवर्गस्य तत् पूर्वम् उक्तमस्ति, पूर्वं प्रतिपादितमस्ति, परन्तु तद् क्रमशः अत्र पुनरपि एकवारं पुनस्मरणाय आगतम् इति कृत्वा वयं तद् दृष्ट्वा पुनः तत्र अग्रे गच्छामः। अत्र इदानीम् अहं तत्र दर्शयामि एकक्षणम्। एतत् पश्यतु, इतः वयम् अग्रे गच्छामः। एकक्षणं रैट्। भवन्तः द्रष्टुं शक्नुवन्ति इदानीं वृत्तिः इति विषयः। वृत्तिः इति पूर्वम् अस्माभिः दृष्टमासीत्। वृत्तिः इति आरम्भदिवसेषु वृत्ति इति विषयः अहम् उक्तवान् आसम्। भवन्तः कदाचित् स्मरेत्, मम प्रथमवर्गेषु वृत्तिविषये दीर्घं प्रतिपादनम् अस्ति। तथापि अत्र क्रमशः अयं विषयः पुस्तकेपि आगतः इति कृत्वा अहं पुनरपि एकवारं तस्मिन् विषये पश्यामि। केवलम् एकवारं दृष्ट्वा वयं गच्छामः। तत्र वृत्ति इत्युक्ते तस्मिन् विषये उक्तं विग्रहवाक्य अवयवपदार्थेभ्यः परः इति उक्तम्। अन्यः यः अयं विशिष्टैकार्थः तत्प्रतिपादिका वृत्ति इति तत्र एकं विवरणं दत्तमस्ति। यदा पदानां समस्तपदानां वा कृत्पदानां वा भिन्नभिन्नप्रकाराः वृत्तयः, तेषां सर्वेषां विग्रहवाक्यं भवति। विग्रहवाक्ये अवयवाः भवन्ति। विग्रहवाक्यं भवति, विग्रहवाक्ये अवयवाः भवन्ति। यदा उदाहरणाय पीतम् अम्बरं यस्य सः पीताम्बरः, पीताम्बरः इति एकं समस्तपदं, तस्य विग्रहवाक्यमस्ति पीतम् अम्बरं यस्य सः। अथवा राज्ञः पुरुषः इति विग्रहवाक्यमस्ति। तत्र राज्ञः इति एक अवयवपदम्, अनन्तरं पुरुषः इति अपर अवयवपदम्। यदा पीतम् इति एक अवयवपदम्, अम्बरम् इति अपर अवयवं पदम्, तदेव विग्रहवाक्य अवयवपदम् इत्युच्यते। अर्थात् विग्रहवाक्ये यानि पदानि भवन्ति तानि अपरस्य अवयवानि भवन्ति। यदा उदाहरणाय यदा समासे अहम् उक्तवान्, यदा वयं पश्यामः तद्धितवृत्ति इति पश्यतु। पार्वती इति शब्दः, पर्वतस्य अपत्यं स्त्री पार्वती इति शब्दः।
तर्हि तत्र अवयवशब्दाः पर्वतस्य, अपत्यं, स्त्री इत्यादिकं विग्रहवाक्य अवयवपदं भवति। तर्हि तस्मात् परः अर्थात् विग्रहवाक्ये अवयवरूपेण यानि पदानि सन्ति तान् पदान् विहाय ततोपि परः अन्यः यः अयं विशिष्ट एकार्थः, अर्थात् तत्र विग्रहपद अवयवस्य अवयवेषु यः अर्थः भवति तान् विहाय एक विशिष्ट अर्थः तत्र भवति। यदा पर्वतस्य इति एकं पदं, तस्य एकः अर्थः, अपत्यम् इति अपरं पदं, तस्य भिन्नः कश्चन अर्थः, स्त्री इति अपरं पदं, तद् भिन्नः कश्चन अर्थः। एतत् त्रयं मिलित्वा किं करोति? एकं विशिष्टम् अर्थं बोधयति, पार्वती इति। एवमस्ति खलु? अर्थात् पर्वतस्य इति एकं पदम् अस्ति, एकम् अवयवपदम् अस्ति, अपत्यमिति अपरम् एकं पदम् अस्ति, स्त्री इति अपरं पदम् अस्ति, परन्तु एतत् त्रयं मिलित्वा पार्वती इति विशिष्टैकार्थः। यदा राज्ञः इति एकं पदं, पुरुषः इति अपरं पदम्, एतद्द्वयं मिलित्वा राजपुरुषः इति विशिष्ट एकार्थः। पीतम् इति अपरः शब्दः, अम्बरम् इति एकः शब्दः, तद्द्वयं मिलित्वा पीताम्बरः इति विशिष्ट एकार्थः। तत् तम् अर्थं तदर्थस्य प्रतिपादिका अस्ति वृत्ति। अर्थात् तम् एकार्थं केन रूपेण प्रतिपादितं भवति? तत् प्रतिपादिका वृत्तिः इति उक्तम्। अर्थात् विशिष्ट एकार्थस्य प्रतिपादिका वृत्ति इत्यर्थः। अर्थात् भिन्न भिन्न वृत्ति भवति, तेन भिन्न भिन्न वृत्त्या तम् अर्थं बोधयति। यदा तद्धितवृत्त्या पर्वतस्य, अपत्यं, स्त्री इत्यादीनाम् अर्थबोधः भवति। एतद् कृद्वृत्तयः अपि भवन्ति। यदा यदा कर्तव्यं, करणीयम् इत्यादि इत्यादि, कर्तुं योग्यम् इति कर्तव्यं, कर्तुं योग्यम् इति करणीयम् इत्यादि इत्यादि, तत्रापि अवयवपदार्थाः भवन्ति। एवं विशिष्ट एकार्थस्य प्रतिपादिका भवति वृत्ति इति उक्तम्। तर्हि तत्र पश्यतु, तस्य इतोपि किञ्चित् विवरणं तत्र दत्तमस्ति। पश्यतु, प्रथमविगृहीतानां पदानां प्रत्येकम् अर्थवत्वेन समुदायशक्त्या विशिष्ट एकार्थ प्रतिपादिका वृत्तिः इति फलितम्। वृत्ति इत्यस्य एवम् अर्थः किमस्ति? प्रथमविगृहीतानां प्रत्येकम् अर्थवत्वेन। यदा प्रथमं विगृहीतवाक्यपदानां किं भवति? प्रत्येकस्य भिन्नं भिन्नम् अर्थं भवति। राज्ञः इति एकः अर्थः, अनन्तरं तत्र पुरुषः इति अपरमर्थं, परन्तु समुदायशक्त्या किं भवति? विशिष्टैकार्थ प्रतिपादिका। अर्थात् तत्र विशिष्टस्य कस्यचित् एकस्य अर्थस्य प्रतिपादिका वृत्तिः इति तस्य आशयः। एतदेव वृत्ति इत्युच्यते। तद् शास्त्रे वृत्ति इति प्रसिद्धमस्ति। तद् वयम् आरम्भे उक्तवान्, तत् पुनरपि एकवारम् एतस्मिन् विषये वदामि। तर्हि अग्रे वयं गच्छामः। वृत्ति पञ्च प्रकाराः सन्ति इति वयं दृष्टवन्तः। महोदय, एकः प्रश्नः। वृत्ति तदर्थं किं गुणः समासे भवति तदेव वृत्ति वा? वृत्ति पञ्च प्रकारकाः भवन्ति। समासे एवम् इति नास्ति। समासः अपि एकः। समासस्य अर्थम्, अर्थस्य गुणम्, अर्थः, तत् अर्थं प्रतिपादः। समासः एका वृत्ति। पश्यतु, अहं दर्शयामि। समासवृत्तिः, कृदन्तवृत्तिः, तद्धितवृत्तिः। एवम् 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 एताः सर्वाः वृत्तयः। एकक्षणं पश्यतु, वृत्तयः पञ्चवृत्तयः भवन्ति इति उक्तं। कृत्त, तद्धित, समास, एकशेष, सनाद्यन्त धातुरूपाः पञ्चवृत्तयः इति सन्ति। एते पञ्चवृत्तयः भवन्ति। एवम् एकमिति नास्ति, पञ्चवृत्तयः सन्ति। तत्रैव वयम् एतदारम्भे प्रतिपादितम् इति मया उक्तं। कृतवृत्तिः अस्ति। यदा कृदन्तप्रकरणं, कृदन्तशब्दाः, यदा कर्तव्यं, करणीयं, यदा गच्छन्, पठन्, शत्र, शानच्, त्वा, तुमुन्, एतत् सर्वं कुत्र भवति? कृत्वृत्ति इति उच्यते। तद्धित इति इदानीम् अहम् उक्तवान्, पर्वतस्य अपत्यम् इत्यादि विषयः।
समासविषयेपि मया इदानीं वयं दृष्टवन्तः। एकशेष इति वयं गतदिवसे एव चर्चां कृतवन्तः। अर्थात् माता च पिता च पितरौ इति एकशेषवृत्तिः अस्ति तत्र। सनाद्यन्तधातवः इति पिपठिषा, पिपठिषति, जिगमिषा इत्यादि इत्यादि तत्र भिन्न भिन्न शब्दाः भवन्ति। एवं तत्र पञ्चवृत्तयः सन्ति इति आरम्भेपि उक्तम्, इदानीमपि उक्तं। तस्य उदाहरणानि अपि तत्र एवं वृत्तिज्ञानं क्वचित् अपेक्षितं भवति इत्यतः वृत्तिः संक्षेपेण निरूपिता अत्र इति उक्तं। कारणं कुत्रचित् तद् आवश्यकमस्ति। तेन कारणेन कृत्तद्धित समास एकशेष सनाद्यन्त धातु इति वृत्तयः इति एवं तस्य विवरणम् अस्ति। तत्र पश्यतु, एतानि उदाहरणानि तत्र दत्तानि सन्ति। यदा कृद्वृत्तिः इति पचति इति पाचकः, तत्र पश्यतु, पचति इति एकः शब्दः, इति इति अपरः शब्दः। एतद्वयं मिलित्वा कस्यचित् अपरस्य अर्थस्य बोधनं करोति। पाचकः इति, पचति इति पाचकः। एवमेव किं भवति, तद्धितवृत्ति वयं जानीमः। दशरथस्य अपत्यं दाशरथिः इति अपरः कश्चन। कारण तत्र वृत्त्यनुसारं तत्र प्रत्ययाः भिन्नाः भवन्ति, प्रत्ययानां स्वभावः भिन्नः भवति, प्रत्ययानाम् अर्थः भिन्नः भवति, शब्दस्य अर्थः भिन्नः भवति। यदा समासवृत्ति, राज्ञः पुत्रः राजपुत्रः इति समासवृत्ति। एकशेषवृत्ति तदेव उक्तं, माता च पिता च पितरौ इति उक्तं। पुनः किमस्ति, सनाद्यन्त धातुवृत्ति, तत्र भिन्न भिन्न प्रकाराः भवन्ति। तत्र चित्राणि उदाहरणानि दर्शितानि सन्ति। यदा पठितुम् इच्छति इति पिपठिषति, पुत्रम् आत्मनः इच्छति इति काम्यच् प्रत्ययः, पुत्र काम्यति। पुनः पुनः अतिशयेन वा नृत्यति इति नरी नृत्यते इत्यादि शब्दाः भवन्ति। एते सर्वे शब्दाः सन् आदि तत्र प्रत्ययाः भवन्ति। तान् प्रत्ययान् उपयुज्य ये शब्दाः भवन्ति, येषां शब्दानां व्युत्पत्ति भवति, ते शब्दाः सनाद्यन्त धातुवृत्तयः तत्र भवन्ति। इति एवं पञ्चवृत्तयः सन्ति इति सामान्यपरिचयः। मूलतः एषः परिचयः आरम्भे एव अभवत्, तदनन्तरमेव समासस्य वयम् आरम्भं कृतवन्तः। एनिवे, एतदेकवारं पुनरपि अत्र भवतां ज्ञानाय एतत् पुरतः स्थापितम्। इदानीं वयम् अग्रे गच्छामः। तत्र पश्यतु, अत्र समासे पदद्वयं भवति। एकं पूर्वपदं भवति, अपरं तु उत्तरपदं भवति। इति पदद्वयं तु भवत्येव। द्वन्द्वसमासे कदाचित् ततोपि अधिकपदानि अपि भवन्ति। कारणं द्वन्द्वसमासस्य एव लिमिटेशन् नास्ति। तत्र वयं दृष्टवन्तः, हरिश्च हरश्च गुरुश्च, हरिहर गुरवः इति वयं दृष्टवन्तः। तत्र द्वयोरेव समासः भवति इति द्वन्द्वसमासे नास्ति, अन्यत्र अस्ति। अत्र पश्यामः, एतद् अग्रे एवमस्ति। अत्र पूर्वोत्तरपदयोः विशेषः इति अध्यायः। अर्थात् पूर्वपदानामपि किञ्चित् वैशिष्ट्यं भवति समासे, उत्तरपदस्यापि वैशिष्ट्यं भवति। तत्र पश्यतु, यदा यदा एतद् वाक्यं रमायाः पतिः रमापतिः इति तत्र एकं वाक्यमस्ति। रमायाः पतिः रमापतिः। अत्र रमायाः इत्यत्र षष्ठी विभक्तिः, पतिः इत्यत्र प्रथमा विभक्तिश्च श्रूयते इति उक्तं। तत्र किं भवति, समासे कृते तयोः द्वयोरपि विभक्त्योः लोपः भवति। अर्थात् यदा रमायाः इति षष्ठी एकवचनं, पतिः इति प्रथमा एकवचनम्, अत्र षष्ठी प्रत्ययः भवति नस् इति, अत्र पतिः इत्यत्र सुप्रत्ययः भवति यदा प्रथमा एकवचनस्य। तर्हि द्वयोरपि विभक्त्योः लोपः भवति। एतदपि अस्माभिः पूर्वं दृष्टमस्ति। पुनरपि पुस्तके क्रमशः अहं गच्छामि इति तद् पुनरपि आयाति। ततः समस्तात् पदात् पुनरपि प्रथमा विभक्तिः क्रियते इति प्रक्रियाक्रमः। अर्थात् पूर्वं ये विभक्तयः भवन्ति, ताः विभक्तयः लुप्ताः भवन्ति। तदनन्तरं समस्तपदात्
भिन्न एक किं भवति विभक्ति भवति इत्यर्थः। तत्र पश्यतु तदर्थमेव इदानीम् एकं पश्यतु यथा पश्यतु अत्र रमायाः पति लौकिकविग्रहः अलौकिकविग्रहः इति अस्माभिः पूर्वं दृष्टः। अर्थात् रमायाः पतिः इति यः विग्रहः दृश्यते सः विग्रहः लौकिकविग्रहः। रमाङस् पतिसु इति यः विग्रहः अस्ति सः विग्रहः अलौकिकविग्रहः। किमर्थम् अलौकिकविग्रहः इति उच्यते? रमायाः पतिः इति सामान्यजनानां व्यवहाराय, रमाङस् पतिसु इति विग्रहः वैयाकरणानां कृते, अर्थात ये व्याकरणशास्त्रं पठन्ति तेषां कृते तत् विग्रहवाक्यं, तस्मादेव अलौकिकविग्रहः इति उच्यते। पूर्वतनं तु लौकिकविग्रहः, ये पठन्ति ते सर्वे तत् जानन्ति। तदा पश्यतु अग्रे एवं भवति, यदा प्रक्रिया भवति तर्हि समासः भवति चेत् समासोत्तरं विभक्तीनां लोपः भवति इति दर्शितं। तत्र विभक्तीनां लोपः इत्युक्ते तत्र ङस् इत्यस्य लोपः भवति, ङस् इत्यस्य लोपः भवति, सुप्रत्ययस्यापि लोपः भवति। तदनन्तरं पुनः किम् अवशिष्यते? पश्यतु, रमा अधिकं पति इति अवशिष्यते। तर्हि तद् मिलित्वा रमापति इति एकः शब्दः भवति। रमापति इति प्रातिपदिकं भवति। प्रातिपदिकम् इत्युच्यते तत्र, तस्यापि प्रातिपदिकसंज्ञा अस्ति, कारणं लुप्ताः प्रत्ययाः। तदनन्तरं रमापति इति समस्तपदं समस्तशब्दः, तदपि एकं प्रातिपदिकमस्ति। कृत्तद्धितसमासाश्च इति नियमः। कृदन्तानां तद्धितान्तानां समासानां च प्रातिपदिकसंज्ञा अस्ति, विधायकं सूत्रं तत् कृत्तद्धितसमासाश्च इति सूत्रं। तदाधारेण अत्र रमापति इति शब्दस्य प्रातिपदिकसंज्ञा, पुनः प्रथमा एकवचनस्य सुप्रत्ययः रमापति, सुप्रत्ययस्य ऋत्वं विसर्गं च भवति, विसर्गः च भवति, रमापतिः इति प्रक्रिया भवति। एवं तत्र सर्वेषामपि समासानां प्रक्रिया भवति इति सामान्यप्रक्रिया नियमः एषः। तर्हि रमापति रमापतिः इति अभवत् तत्। तदनन्तरम् इदानीम् एतदितः पूर्वमपि अस्माभिः दृष्टम्, अस्माभिः चर्चितं च। इदानीं केचन विषयाः अचर्चिताः विषयाः सन्ति, सामान्यनियमाः, केचन विशेषनियमाः, तत्र वयं चर्चां कुर्मः। इदानीं तत्र पूर्वपदस्यापि केचन नियमाः भवन्ति, उत्तरपदस्यापि केचन नियमाः भवन्ति समासे। पूर्वपदस्य नियमाः अनन्तरम् उत्तरपदस्य नियमाः इति द्विधा। तत्र पूर्वपदस्य नियमाः द्विधा भवति। किं किमस्ति तत्र? सामान्याः अनन्तरं विशेषाः इति तत्र नियमद्वयं। सामान्यनियमाः अपि तत्र सन्ति, विशेषनियमाः अपि अत्र सन्ति। तत्र सामान्यविशेष इति द्विधा तत्र अस्ति। पूर्वपदस्य नियमाः द्विधा इति, सामान्याः विशेषाः च। तत्र पुनः पश्यतु, समासे पूर्वपदस्य सामान्यनियमाः के इति अत्र चर्चायाः विषयः। तत्र कथं भवति, कथं प्रक्रियायां तस्य प्रयोगः कथं भवति इत्यादि विषये अत्र चर्चा भवति। इदानीम् अत्र चर्चायाः विषयः अस्ति पूर्वपदस्य सामान्यनियमाः। तत्र पश्यतु, सर्वेषु समासेषु एते सामान्यनियमाः सम्भवन्ति। तत्र एवमस्ति, समासे जाते पूर्वपदस्य विभक्तेः लोपे कृते तत्पदं प्रातिपदिकरूपेण स्थितं भवति इति। पूर्वपदस्य विभक्तेः लोपे कृते, अर्थात् यदा पूर्वम् उक्तं रमायाः इत्यत्र रमा ङस्, तर्हि पूर्वपदस्य विभक्ति इत्युक्ते रमा शब्दात् ङस्, तस्य पदं च प्रातिपदिकरूपेण स्थितं भवति। अतः समासे कृते पूर्वपदस्य प्रातिपदिकं झटिति सदा स्मरणीयं, तदा इमे अंशाः स्मरणीयाः। तर्हि पूर्वपदस्य प्रातिपदिकं झटिति सदा स्मरणीयम् इति अस्ति। तत्र इमे अंशाः स्मरणीयाः। तत्र किं किं भवति? तत्र सन्धि करणीया भवति प्रथमं। तत्र एकः विषयः अस्ति सन्धि।
सन्धीनाम् अवसरः अस्ति चेत् सन्धिः करणीय एव। अर्थात् यत्र सन्धिकरण कर्तुम् अवसरः अस्ति तत्र सन्धि करणीया एव। यदा यदा उदाहरणाय पश्यतु, एतत् पश्यामः। भगवतः अनुग्रहः इति समासः, विग्रह, तस्य समासः अस्ति भगवदनुग्रहः इति अस्ति। भगवतः अनुग्रहः इति पदद्वयं समासः जातः भगवदनुग्रहः। तर्हि तत्र कथमस्ति इत्युक्ते पश्यतु, तत्र भगवतः इति शब्दस्य विभक्तिलोपे कृते भगवत् इति शब्दः, अनुग्रहः इति शब्दस्य विभक्तिलोपे कृते अनुग्रह इति शब्दः। तर्हि भगवत् प्लस अनुग्रहः, तत्र सन्धि, तत्र तकारस्य स्थाने दकारादेशः भवति, भगवदनुग्रहः इति सन्धि नियमः तत्र प्रवृत्तः। तत्र सन्धि नियमः आगतः, तकारस्य स्थाने दकारादेशः जातः। अत्र पश्यतु, अत्र सन्धि अस्ति, अर्थात् यदा तत्र जस्त्वम् इति जस्त्वसन्धि, जस्त्वसन्धि, कारणं वयम् इतः पूर्वं तत् पठितवन्तः। जस्त्वसन्धि, सन्धि प्रकरणस्य सन्दर्भे वयं दृष्टवन्तः एतत्। अत्र जस्त्वसन्धि भवति। जस्त्वसन्धि भवति चेत् किं भवति? तकारस्य स्थाने तत्र दकारः भगवदनुग्रहः इत्युक्ते तस्य आशयः एवमस्ति। तत्र प्रथमम् एकं स्मर्तव्यं, यदा समासः पूर्वपदस्य यदि विभक्तेः लोपः जातः, उत्तरपदेन सह तस्य योगः भवति, तस्मिन् सन्दर्भे सन्धिकार्यम् अपेक्षितं चेत् तत् करणीयम् इति प्रथमः सामान्यः अंशः। द्वितीयः अंशः नकारस्य लोपः इति द्वितीयः अंशः। समासे नकारस्य लोपः करणीयः भवति। कस्य नकारस्य लोपः? तदग्रे उक्तम्। नकारान्तं प्रातिपदिकं चेत् नकारस्य लोपः कर्तव्यः। यदा उदाहरणाय पश्यतु, राज्ञः पुरुषः इति तत्र एकः समासः। राज्ञः पुरुषः, तत्र किं भवति? तत्र मूलपदं किमस्ति? पूर्वपदं राजन् इति अस्ति। राजन् इति नकारान्त शब्दः अस्ति। तर्हि राजन्नस्, राजन्नस् विभक्ति प्रत्ययः, तस्य लोपः भवति चेत् राजन्। पुरुष शब्दात् विभक्ति लोपः भवति चेत् पुरुष इति भवति। पश्यतु, अत्र राजन् शब्दः नकारान्त शब्दः, राजन् शब्दः नकारान्त शब्दः। अत्र नियमः एवमस्ति, यदि पूर्व शब्दः प्रातिपदिकं तद् नकारान्त प्रातिपदिकम् अस्ति चेत् तस्य नकारस्य लोपः कर्तव्यः इति द्वितीयः अंशः स्मर्तव्यः। राजन् प्लस पुरुषः राजपुरुषः इति भवति। राजन् पुरुषः राजं पुरुषः इति भवति। तत्र नकारस्य लोपः यदि न क्रियते तर्हि राजं पुरुषः इति रूपं भवति। तर्हि नकारस्य लोपः अवश्यं तत्र करणीयः। सर्वेषामपि नकारान्त शब्दानाम् अयं नियमः। पुनः तृतीयः विषयः नञः लोपः। नञः लोपः इत्युक्ते तत्र किं भवति? तत्र पश्यतु, नै समासे नकारस्य लोपः करणीयः। नकारस्य इति केवलं न इति व्यञ्जनस्य लोपः करणीयः। पश्यतु, नै समासे नकारस्य इत्युक्ते न व्यञ्जनस्य, अकारस्य लोपः न भवति। न इति केवलं व्यञ्जनस्य लोपः भवति, तत्र अकारः तु भवत्येव। पश्यतु, न धर्मः, अत्र पश्यतु, न धर्मः। न धर्मः इत्यत्र तस्य समासः भवति अधर्मः। तस्य समासः भवति अधर्मः इति समासः। तर्हि पश्यतु, तत्र नकारस्य लोपः जातः, न इति व्यञ्जनस्य लोपः जातः। कथं? पश्यतु एव, न इत्युक्ते न प्लस आ इति न धर्म इति, तत्र नकारस्य लोपे कृते अ इति अवशिष्यते, अधर्म इति भवति इति तत्र नियमः। न धर्मः, तर्हि
न इत्यस्य व्यञ्जनस्य लोपः भवति, स्वरः अवशिष्यते अकारः इति स्वरः अवशिष्यते, तर्हि अधर्मः इति भवति तत्र नियमः। इति तृतीयः नियमः। चतुर्थः नियमः सामान्यनियमः एवमस्ति, नुडागमः इति। नुडागमः इत्युक्ते किं भवति तदपि दर्शयामः। तत्र एवमस्ति, नैसमासे उत्तरपदं यदि स्वरादि भवति तर्हि नलोपे जाते अकारान्तात् अकारात् परे नुट् इति आगमः करणीयः इति अस्ति। यदा आदेशः इव अपरः कश्चन प्रकारः अस्ति आगमः इति वयं दृष्टवन्तः, वयं पठितवन्तः। यदा ये मम सन्धि प्रकरणवर्गं प्रति आगतवन्तः, ngamo ह्रस्वादजि ngमुन्नित्यम् इत्यादि आगम प्रतिपादक प्रत्यङ् आत्मा इत्यादि इत्यादि आगमः भवति। आगमः इति एडिङ्ग् भवति, एडिशन् एक शब्दः एक वर्णः भवति इति। यदा पश्यतु अत्र न अनन्तरम् ईश्वरः इति अस्ति। अत्र पश्यतु उत्तरपदस्य आरम्भः कीदृशवर्णेन, स्वरेण आरम्भः भवति। उत्तरपदस्य आरम्भवर्णः स्वरः। पूर्वं तथा नासीत्। यदा अधर्मः इत्यत्र न धर्मः अधर्मः इति आसीत्, तत्र आरम्भः व्यञ्जनवर्णेन आसीत् ध इति। परन्तु अत्र तथा नास्ति। अत्र द्वितीयपदम् उत्तरपदं तस्य आरम्भः स्वरादि अस्ति, आरम्भः स्वरेण ईश्वरः इति। तर्हि तस्मिन् सन्दर्भे यदा नकारास्य लोपः तु भवत्येव, तत्र अ इति भवत्येव, परन्तु तदुपरि एक नकारस्य आगमः भवति। कथम् इति पश्यामः। एवमस्ति, पश्यतु अत्र कथमस्ति, न इति अस्ति। न इत्यत्र नकारः प्लस् अकारः ईश्वरः, तर्हि अ ईश्वरः इति भवति। अ ईश्वरः इति न प्रयोगः भवति, तन्मध्ये नुट् इति आगमः भवति। नुट् आगमः भवति चेत् तत्र यत्संज्ञालोपः अन्येषां वर्णानां न इति अवशिष्यते। तर्हि अ न ईश्वरः अनीश्वरः इति भवति, तत्र रूपं भवति अनीश्वरः इति भवति। यदा न अश्वः अनश्वः इति भवति, न अश्वः अनश्वः इति भवति, कारणं तत्रापि नुडागमः भवति। एवं तत्र कश्चन विशेष नियमः अस्ति। एतावदेव तस्मिन् विषये सामान्य विषये प्रतिपादनीयमस्ति। सामान्य विषये एवं प्रतिपाद्य तत्र वयम् अग्रे गच्छामः। तत्र केचन विशेष नियमाः सन्ति। एतत् ज्ञात्वा वयं पुनः शब्दानां समस्तरूपाणाम् इतोपि अभ्यासं कुर्मः। कारणम् एकैकस्य विषये बहवः शब्दाः अस्माभिः द्रष्टव्याः सन्ति, परन्तु तत्पूर्वम् एतेषां नियमानां किञ्चित् अस्माभिः ध्यानं दातव्यमस्ति। इदानीं पूर्वपदस्य सामान्यनियमानां विषये प्रतिपादनं जातम्। इदानीं विशेषनियमानां प्रतिपादनम् अग्रे भवति। तत् पश्यामः वयं। तत्र किं किम् अस्ति इति वयं पश्यामः। तत्र प्रथममस्ति, केषुचित् समासेषु एव विशेषनियमाः सम्भवन्ति इति सामान्यम् एक टिप्पणी। सर्वत्र न भवति। केषुचित् समासेषु एव पूर्वपदेषु विशेषनियमाः सम्भवन्ति। तत्र एकैकनियमं वयं पश्यामः। पुंवद्भावः इति एकः नियमः। पुंवद्भावः इति अस्ति। पुंवद्भावः इति पुल्लिङ्गवत् प्रयोगः भवति इत्यर्थः। पुंवद्भावः नाम पुल्लिङ्गवत् प्रयोगः भवति। कुत्र भवति इति वयं पश्यामः। यदा स्त्रीलिङ्गस्य मूलपदं स्त्रीलिङ्गं भवति। मूलपदं स्त्रीलिङ्गं भवति चेदपि यदा तत्र समासोत्तरं तत्र तत्पुल्लिङ्गवत् तस्य प्रयोगः भवति। तदेव पुंवद्भावः इत्युच्यते। अर्थात् मूलपदं स्त्रीलिङ्गपदं भवति, समासोत्तरं तस्य पुल्लिङ्गत्वम् आयाति। तादृश केचन नियमाः सन्ति। तदेव तत्र प्रतिपादयति। पश्यतु, कर्मधारयसमासः।
कर्मधारय समासे समानाधिकरण बहुव्रीहौ च उभयतापि कुत्र कुत्र एकः कर्मधारय समासः अपरन्तु समानाधिकरण बहुव्रीहि पूर्ववदं स्त्रीलिंगे विद्यमानं सत् भाषित पुंस्कमपि यदि भवति तर्हि पुल्लिंगवत् रूपं प्राप्नोति। भाषित पुंस्कम् इति एकं टेक्निकल टर्म अस्ति। भाषित पुंस्कम् इत्युक्ते उभयलिङ्गकम् इत्यर्थः। कानिचन पदानि भवन्ति तेषां पदानां प्रयोगः पुल्लिङ्गेऽपि भवति स्त्रीलिङ्गेऽपि भवति। तादृशानां पदानां नाम अस्ति भाषित पुंस्कम् इति। अर्थात् एक एव शब्दः पुल्लिङ्गेऽपि प्रयुज्यते स्त्रीलिङ्गेऽपि प्रयुज्यते। तादृशशब्दानां व्याकरणशास्त्रे एक विशिष्टं विशिष्टः पारिभाषिकः शब्दः किं भाषितपुंस्कम् इति। भाषितपुंस्कम् इति पारिभाषिकः शब्दः टेक्निकल टर्म। कस्य कृते उभयतापि प्रयोगः भवति। अर्थात् पुल्लिङ्गेऽपि प्रयोगः भवति स्त्रीलिङ्गेऽपि प्रयोगः भवति। तादृशशब्दानां भाषितपुंस्कम् इत्युच्यते। तर्हि कर्मधारय समासे समानाधिकरण बहुव्रीहौ च यदि पूर्वपदं स्त्रीलिङ्गे भवति तत्र भाषितपुंस्कमपि तत्र उक्तमस्ति। तत्र किं भवति तत्र उभयलिङ्गकं तर्हि पुल्लिङ्गवत् रूपं प्राप्नोति इति अस्ति। पुल्लिङ्गवत् रूपं प्राप्नोति इति तत्र नियमः। पश्यामः तत्र कथमस्ति इति। यदा उदाहरणाय तत्र कर्म यदा पश्यतु कर्म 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 इत्युक्ते कर्मधारय समासः इति। कर्म इत्युक्ते कर्मधारय समासस्य उदाहरणं तत्र दत्तमस्ति। कर्मधारय समासस्य उदाहरणे पश्यतु दीर्घा रज्जुः इति अस्ति। दीर्घा रज्जुः कर्मधारय समासः। अत्र दीर्घा इति शब्दः एकः विशेषणवाचकः शब्दः। तस्य पुल्लिङ्गेऽपि प्रयोगः भवति स्त्रीलिङ्गेऽपि प्रयोगः भवति नपुंसकलिङ्गेऽपि प्रयोगः भवति। तद् विशेष्यानुसारं भवति। अत्र रज्जुः इति स्त्रीलिङ्गशब्दः दीर्घा इति तस्य विशेषणं तस्मात् स्त्रीलिङ्गशब्दः। परन्तु दीर्घशब्दः भाषितपुंस्कम् अस्ति। सन्दर्भानुसारं तस्य पुल्लिङ्गेऽपि प्रयोगः भवति स्त्रीलिङ्गेऽपि प्रयोगः भवति नपुंसकलिङ्गेऽपि प्रयोगः भवति। अत्र नपुंसकलिङ्गविषयः नास्ति इति तत् स्त्रीलिङ्गे प्रयोगः। तर्हि इदानीम् अस्माकं नियमानुसारं किं भवति दीर्घशब्दस्य समासोत्तरं पुल्लिङ्गवत् भवति। पुल्लिङ्गवत् भवति इत्युक्ते किं भवति तत्र दीर्घा इति स्त्रीलिङ्गः न भवति दीर्घ इति पुल्लिङ्गे भवति। पश्यतु दीर्घारज्जुः इति समासोत्तरं दीर्घारज्जुः इति पदं न भवति। दीर्घारज्जुः इत्यत्र पदस्य किं भवति तत्र दीर्घरज्जु इति भवति। पश्यतु अत्र एव नियमः। दीर्घारज्जुः तत्र स्त्रीलिङ्गमस्ति दीर्घा इति तत्समासोत्तरं कर्मधारय समासोत्तरं तस्य पुल्लिङ्गरूपेण तत्परिवर्तितं भवति। तर्हि दीर्घरज्जुः इति प्रयोगः भवति। दीर्घरज्जुः इति तत्र प्रयोगः अस्ति। एतत् ज्ञातम् इदं ज्ञातं स्यात्। तर्हि अत्र एवमस्ति। एतदेकम् एकं कर्मधारयस्य उदाहरणम् एकैकम् उदाहरणमेव अत्र दर्शयति। अन्यत्र वयं प्रयोगे वयं पुनः एतद् अवगन्तुं शक्नुमः। इदानीं केवलम् एकैकम् उदाहरणं पश्यामः। एतस्य भिन्नभिन्नप्रयोगानपि वयम् अग्रिमवर्गेषु वयं पठामः। बहुव्रीहिसमासः। बहुव्रीहिसमासस्य एवमस्ति। यदा उदाहरणाय तत्र स्थितप्रज्ञः इति शब्दः। स्थितप्रज्ञः इति अस्ति। स्थितप्रज्ञः इत्यस्य विग्रहवाक्यं किमस्ति भवन्तः पठन्तु। कथं समासः अस्ति तस्य विग्रहवाक्यं कथमस्ति बहुव्रीहि समासः। स्थिता प्रज्ञा यस्य सः स्थिता प्रज्ञा यस्य सः इति तत्र विग्रहवाक्यम् अस्ति। पश्यतु अत्र पूर्वपदं स्त्रीलिङ्गे अस्ति
उत्तरपदं स्त्रीलिङ्गमस्ति विशिष्यं विशेष्यं तेन कारणेन पूर्वपदमपि स्त्रीलिङ्गे अस्ति तत्र नियमः एवमस्ति स्थितशब्दः अपि भाषितपुंस्कमस्ति स्थितशब्दः अपि विशेषानुसारं तस्यापि स्थितः इत्यपि भवति स्थिता इत्यपि भवति स्थितम् इत्यपि भवति तस्मात् स्थिता इति शब्दः भाषितपुंस्कमस्ति तर्हि समासोत्तरं किं भवति तस्यापि प्रयोगः समासोत्तरं तत्र कथं भवति पुल्लिङ्गे प्रयोगः भवति स्थितप्रज्ञः इति भवति स्थिता प्रज्ञा इति अस्ति तर्हि तत्र स्थित इति भवति पुल्लिङ्गे अनन्तरं प्रज्ञा इति स्थितप्रज्ञः इति तत्र पुल्लिङ्गे भवति तस्य प्रयोगः भवति एवं तत्र नियमः तर्हि स्थितप्रज्ञः इत्यत्र स्थिता इत्यस्य स्थाने स्थित इति तदेव पूर्वोक्तं विशेषनियमः पुंवद्भावः इति एकं वैशिष्ट्यं तदनन्तरं पुनः अग्रे वयं गच्छामः तत्र द्वितीयं वैशिष्ट्यम् एतदस्ति तदस्ति महतः आत्वम् इति अस्ति महतः आत्वं महतः आत्वं नाम किमस्ति कर्मधारये समानाधिकरणबहुव्रीहौ च महतः तकारस्य आकारः भवति इति अस्ति आन्महतः समानाधिकरण जातीययोः इति एकं सूत्रमस्ति तत्सूत्रेण अयं नियमः भवति तत्र किं भवति सूत्राणाम् अध्ययनं वयम् अत्र न कुर्मः केवलम् उक्तवान् तावदेव कर्मधारये समानाधिकरण बहुव्रीहौ च किं भवति महतः तकारस्य स्थाने महत् इति शब्दः तस्य तकारस्य स्थाने आकारादेशः भवति इति उक्तं यदा उदाहरणाय कर्मधारय समासं वयं पश्यामः कर्मधारय समासे पश्यतु महान् देवः इति अस्ति महान् देवः इति कर्मधारय समासे किञ्चित् विशिष्टं भवति कर्मधारये समानाधिकरणं भवति इति कृत्वा महान् देवः इति भवति तत्र तु अधिक एतत् नास्ति महान् देवः महादेवः इति तु भवत्येव तत्र महान् इति तत्र नकारस्य केवलं लोपः एव भवति तत्र एव एतत् पश्यतु महान् देवः इत्यत्र यदा वयं तत्र एतत् प्रत्यक्षं महान् देवः इति पश्यामः चेत् तद् वयम् अवगन्तुं न शक्नुमः कारणं महान् इति प्रथमा एकवचनम् अस्ति तस्य लौकिकविग्रहं पश्यामः चेदेव वयम् अवगन्तुं शक्नुमः तत्र अयं नियमः कथं भवति इति महान् देवः इत्यस्य लौकिकविग्रहः कथं भवति महान् इत्यत्र मूलपदमस्ति महत् प्रातिपदिकं महत् अनन्तरं देवः महत्सु अनन्तरं देवासु इति अस्ति तर्हि तत्र किं भवति महत् इत्यस्य तकारस्य स्थाने तत्र आकारादेशः भवति तर्हि मह आ देवः तत्र सवर्णदीर्घः भवति मह प्लस आ इत्यत्र सवर्णदीर्घः भवति चेत् महा देवः इति प्रयोगः भवति तर्हि तत्र पश्यतु तकारस्य स्थाने आकारादेशः भवति तत्र तकारस्य स्थाने आकारादेशः एवं मह प्लस आ महा महादेवः इति तत्र प्रयोगः भवति इति एकमस्ति बहुव्रीहिसमासस्य उदाहरणं पश्यतु महती सेना यस्य सः अर्थात यस्य समीपं महती सेना अस्ति इति एवमस्ति खलु विग्रहवाक्यं किमस्ति महती सेना यस्य सः इति विग्रहवाक्यं तत्र एवं पश्यामः वयं महती सेना इत्यत्र महत् महती इत्यस्यापि मूलपदं तु महत् इति अस्ति मूलपदं तु महत् इति अस्ति सेना इति अस्ति अत्र पश्यतु मह
अनन्तरम् आ अनन्तरं सेना महासेना इति तत्र भवति महासेना इति तत्र तस्य विवरणं भवति पश्यतु अत्रापि तकारस्य स्थाने आकारादेशः भवति आकारादेशः भवति चेत् तत्र महासेना इति प्रयोगः भवति महासेना इति भवति अनन्तरं पुल्लिङ्गशब्दः इति कृत्वा महासेनः इति तत्र प्रयोगः भवति तत्र किञ्चित् मुद्रणे दोषः जातः महासेना इति नास्ति तत्र महासेना इति भवत्येव महासेना इति तदनन्तरं पुनः तस्य किं भवति पुल्लिङ्गशब्दः अस्ति इति कृत्वा महासेनः इति तस्य विवरणे एवं भवति महा आ सेना महा प्लस सेना अत्र वस्तुतः एवं भवितव्यमस्ति एवं भवति महा प्लस सेना तर्हि तदनन्तरं किं भवति मूलशब्दः किञ्चित् मम मुद्रणे दोषः जातः एवं भवति महासेनः इति भवति तत्र एवं कारण तद् मूल महती सेना यस्य सः इति पुल्लिङ्गशब्दः अस्ति खलु तेन कारणेन तत्र एवं भवति अग्रे पश्यामः यदा तत्र अस्ति आनङ् भवति कुत्रचित् आनङ् इति एकः प्रत्ययः अस्ति आनङ् इति एकः प्रत्ययः भवति तदपि कुत्रचित् भवति आनङ् प्रत्ययः तत् कथं भवति कुत्र भवति इति वयं पश्यामः यदा पश्यतु विद्यायोनिसम्बन्धिनां रुदन्तानां द्वन्द्वे आनङ् भवति आनङ् इति प्रत्ययः आनङ् इति प्रत्ययः आ इति भवति तत्र एकः विशिष्ट आकारः भवति तत्र एवमस्ति पुत्रशब्दे परेऽपि भवति इति उक्तं पुत्रशब्देऽपि परेऽपि भवति इति आनङ् इत्युक्ते आ इत्येव भवति तत्र विद्यासम्बन्धः अथवा माता पिता इत्यादि सम्बन्धः योनिसम्बन्धः इत्युच्यते यदा पश्यतु माता च पिता च माता पितरौ इति अस्ति तत्र कथं भवति इत्युक्ते आकारः कथं भवति इति वयं पश्यामः माता इति पिता इति मूलप्रातिपदिकं किमस्ति मातृ पितृ पश्यतु एवमस्ति खलु मातृ पितृ इति अस्ति मातृ पितृ इति अस्ति चेत् मूल यथा समासः भवति चेत् किं भवति विभक्तिलोपः तु भवति एव अस्ति माता इति शब्दः मातृ इति शब्दस्य प्रथमा विभक्तौ एकवचनम् अस्ति माता पितृशब्दस्य प्रथमा विभक्तौ एकवचनम् अस्ति पिता मूलशब्दः किमस्ति मातृ पितृ इति मूलशब्दः तर्हि तत्र किमस्ति माता इति भवति ऋकारस्य स्थाने आकारः भवति मातृ इत्यस्मात् आनङ् इति भवति तर्हि मातृ आ माता ऋकारस्य स्थाने आ भवति माता पितृ इति तद् मिलित्वा माता पितरौ इति भवति तदेव तत्र ऋतन्तशब्दानां स्थाने द्वन्द्वे आनङ् भवति अत्र ऋतन्तशब्दः मातृ इति ऋकारान्तशब्दः मातृ इति ऋकारान्तशब्दः तर्हि तस्य स्थाने किं भवति मातृ इत्यस्य स्थाने माता इति भवति माता प्लस पितृ माता पितरौ इति एकम् उदाहरणम् अपरमपि इतोपि तत्र पश्यतु एतद् अपरमस्ति पिता च पुत्रश्च पिता पुत्रौ इति भवति पितृपुत्रौ इति न भवति पिता च पुत्रश्च पिता पुत्रौ कारणं तत्रापि एवमस्ति तत्र पिता च पुत्रश्च पिता पुत्रौ कारण पितृ इति शब्दः पुत्रः इति शब्दः ऋ इत्यस्य स्थाने पितरौ इति तत्र भवतः इतोपि एकमस्ति दीर्घः इति अस्ति कर्मव्यतिकार बहुव्रीहि यदा वयं कर्मव्यतिहार वयं दृष्टवन्तः किमस्ति मुष्टि मुष्टि इत्यादि केशा केशी इत्यादि उदाहरणानि वयं दृष्टवन्तः आरम्भे तत्र कर्मव्यतिहारः इति भवति कर्मव्यतिहारः इत्युक्ते एकः अपरस्य मुष्टिं गृह्णाति सः अपरस्य मुष्टिं गृह्णाति एवं युद्धं करोति तर्हि मुष्टि मुष्टि इति उच्यते केशेषु केशेषु गृहीत्वा युद्धं करोति इति केशाकेशी
तादृशशब्दानां कर्मव्यतिहार बहुव्रीहि इति उच्यते। तर्हि कर्मव्यतिहार बहुव्रीहौ स्वरान्तस्य पूर्वपदस्य दीर्घः भवति इति अस्ति। स्वरान्तः भवति शब्दः, तर्हि दीर्घः भवति। उदाहरणाय पश्यतु, मुष्ट्या मुष्ट्या प्रहृत्य इदं युद्धं प्रवृत्तम् इति अस्ति। मुष्ट्या मुष्ट्या प्रहृत्य इदं युद्धं प्रवृत्तम्। तर्हि तत्र मुष्टि मुष्टि इति भवति, कारणं तत्र मूलशब्दः कथमस्ति, मुष्टि इति ह्रस्वः, द्वितीयपदमपि मुष्टि इति ह्रस्वः। तर्हि पूर्वपदस्य किं भवति इति उक्तं, स्वरान्तस्य पूर्वपदस्य दीर्घः भवति। पूर्वपदं मुष्टि, इकारान्तः अस्ति, स्वरान्तः अस्ति, तर्हि तस्य इकारस्य स्थाने दीर्घः भवति। तर्हि मुष्टि मुष्टि इति प्रयोगः भवति। मुष्टि मुष्टि इति प्रयोगः भवति। एवं तस्य दीर्घस्य विषयः एवमस्ति। एतावदेव तस्य सामान्यनियमाः, एतत् पूर्वपदस्य नियमाः एते सन्ति। पूर्वपदस्य सामान्यनियमाः, अनन्तरं पूर्वपदस्य विशेषनियमाः च अत्र इदानीं प्रतिपादिताः। तदनन्तरं तत्र पुनः अग्रे अस्माभिः गन्तव्यमस्ति उत्तरपदस्य नियमाः इति। उत्तरपदस्य नियमाः एकैकस्मिन् समासे प्रत्येकं तद् भिन्नं भवति। तत्र एकैकस्य भिन्नभिन्नप्रकारः भवति। तर्हि तदर्थं किञ्चित् दीर्घं प्रकरणमस्ति उत्तरपदस्य नियमाः इति। तद् वयम् अहं पश्यामि इदानीं तस्य आरम्भार्थं समयः नास्ति। वयमेव कुर्मः, एतस्य विवरणं वयम् अग्रिमसप्ताहे वयं कुर्मः उत्तरपदस्य नियमानां विषये। इदानीम् अहं पश्यामि किञ्चित् वयम् अत्रैव तिष्ठामः। इदानीं कोऽपि शान्तिमन्त्रेण वयं समापयामः। भवन्तः कोऽपि वदति वा? अहं वदामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।